ॐ पाणिनिकात्यायनपतञ्जलिभ्यो नमः। प्रियाः छात्राः, महाभाष्यस्य गतकालांशे वयं पश्पशाह्निकस्य विषये अध्ययनं कृतवन्तः। तत्र पश्पशा शब्दः भवन्तः जानन्ति यत् भूमिका अर्थे रूढः वर्तते। स्पशबाधने धातोः निष्पन्नः अयं शब्दः। महाभाष्यकारेण तत्र व्याकरणपदार्थः, शब्दानुशासनस्य प्रयोजनानि, गौणप्रयोजनं, मुख्यप्रयोजनं, व्याकरणं कुत्र प्रवर्तते, पुनश्च शब्दः अर्थः तयोः सम्बन्धः, वर्णाः तेषां वर्णानाम् उपदेशस्य प्रयोजनं, वर्णोपदेशस्य फलं किं, शास्त्रस्य प्रवृत्तिः, पुनश्च शास्त्रनिर्माणव्यवस्थायां प्रत्याहारसूत्राणि आगच्छन्ति। यथा भवन्तः वैयाकरणसिद्धान्तकौमुद्यां, लघुसिद्धान्तकौमुद्यां च पठितवन्तः। ऐ उण् ऋल् ऋक् इत्यादीनि सूत्राणि सन्ति। एतानि नैव अनर्थकानि सन्ति, यतोहि अनर्थकस्य कुत्रचिदपि प्रवृत्तिर्न भवति। तर्हि एतानि सार्थकानि सूत्राणि सन्ति। अतएव अणादिसंज्ञा अर्थानि इति प्रयोजनम् उक्तम्। अणप्रत्याहारस्य सिद्ध्यर्थं तावत् अयुण् इति सूत्रमस्ति, लणसूत्रघटकणकारः अपि अस्ति। एवं तत्र सन्देहः जायते, जाते सन्देहे सति। इमानि सूत्राणि अनर्थकानि सन्देहोत्पादकानि भवन्ति इति न मन्तव्यम्, यतोहि लक्षणम् अलक्षणं न भवति सन्देहे जाते। तस्य व्याख्यानेन प्रतिपत्तिर्निश्चयः कर्तव्यः भवति। अतः भाष्यकारेण अपि स्वपदानि च वर्ण्यन्ते, सूत्रार्थो वर्ण्यते यत्र इति उक्त्वा सूत्रं प्रथमं प्रस्तौति। तत्र प्रत्याहाराह्निके ऐ उण् इति। तत्पूर्वम् इदं सूत्रं शिवसूत्रम् अस्ति इति लिखितं वर्तते। शिवसूत्रं नाम शिवस्य सूत्रं, शिवसूत्रम् अत्र षष्ठीसमासः। यथा मया पूर्वम् उक्तं, सूत्रशब्दः अल्पाक्षरत्वे सति बहुवर्थबोधकत्वं सूत्रत्वम्। एवं च नृत्तावसाने नटराजराजो ननाद ढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एताद्विमर्शे शिवसूत्रजालम्। एतत् सूत्रजालं व्याकरणस्य वर्तते। एवं व्याकरणमपि तादृशं सूत्रजालमस्ति यत्र यावन्तः अपि विश्वस्य शब्दाः तावन्तः सर्वे अपि अनेनैव सूत्रजालेन सिद्ध्यन्ति। यथा जालेन मत्स्याः समुद्रसु विचरन्ति तथापि ते आगच्छन्ति, नदीषु विचरन्ति तथा ते आगच्छन्ति, तथैव अनेन पाणिनिसूत्रजालेन सर्वे अपि शब्दाः आगच्छन्ति। छात्राः तान् जानन्ति। अतएव अल्पाक्षरत्वे सति बहुवर्थबोधकत्वं सूत्रत्वम् इति सार्थकताम् एति। अपरञ्च अस्य प्रयोजनम् अल्पवर्णद्वारा अधिकज्ञानं भवेत् तदर्थमपि अस्ति। अतएव लघ्वर्थं चाधेयं व्याकरणम् इति भगवता पतञ्जलिना स्वकीये महाभाष्ये उक्तम्। अत्र शिवसूत्रम् अनन्तरं लिखितमस्ति प्रत्याहाराह्निकं। तत्र पश्पशाह्निकम् इत्यत्र आह्निकशब्दस्य विचारः जातः। इदानीम् अयुणसूत्रे अयुण् इति अ इ उण् इति प्रथमं सूत्रमस्ति। तत्र
अकारः इकारः उकारः इति त्रयः वर्णाः अयुण् पदवाच्याः भवन्ति। अत्र विचार्यते णकारः इति कथं न बोध्यते, तदा उच्यते प्रत्याहारेषु इतां न ग्रहणम् अन्तिमस्य वर्णस्य अनुबन्धकस्य तत्र ग्रहणं न भवति। एतस्य उदाहरणं वयं यथा जानीमः, यथा कश्चन कथयति कदलीफलमानयतु। कदलीफलस्यानयने तत्र कदलीफलस्य यत् सारभूतं भवति तत् जनाः खादन्ति, किन्तु तस्य यद् बहिः भवति आवरणं तुषः, तस्य भक्षणं न भवति, स तु तस्य रक्षणार्थं भवति। तथैव अत्र अयुणसूत्रे अपि यः णकारः अस्ति तत्र अकार इकार उकाराणां रक्षणार्थः अनुबन्धः वर्तते। अयम् अयुणसूत्रे पुनः विचार्यते यत् अकारः इकारः उकारः अस्ति, अतः अकार इकारयोः मध्ये गुणः कथं न भवति। आदगुणः इति सूत्रेण उप इन्द्रः इत्यत्र यथा उपेन्द्रः भवति तथैव अये उण् इति कथं न भवति। तदा उच्यते अयं तु वर्णराशिः अस्ति, उपदेशकाले तत्र संज्ञा न भवति, तत्र संधिर्न जायते, यतोहि संज्ञाभंग भयात्। अकारः गुणपदवाच्यः अस्ति, इकारः इकपदवाच्यः अस्ति, उकारः अपि इकपदवाच्यः अस्ति। अतः यदि उपदेशकाले एव संधिः स्यात् तर्हि संज्ञाभङ्गः स्यात्। अपरञ्च बोधे काठिन्यं स्यात्। अस्य द्वितीयो समाधानं यत् अ इ उ एते शादिगणे पठिताः, अतः चादयो सत्वे अद्रव्यार्थाश्चादयोः निपातः शु। एते अद्रव्यार्थाः सन्ति लिङ्गसंख्यान्वयित्वं द्रव्यत्वम्। अत्र लिङ्गस्य भावः अस्ति, संख्यायाश्च भावः अस्ति, अतः निपातसंज्ञा भवति। निपात एका जनाङ्ग इति सूत्रेण एको अच निपात आङ्वर्जः प्रगृह्यः स्यात्। प्रगृह्यसंज्ञायाः फलं प्लुतप्रगृह्य अच नित्यम् इति सूत्रेण प्रकृतिभावस्य जायते। प्रकृतिभावात् तत्र संधिर्न इति तृतीयं तत्र समाधानं वर्तते। अनन्तरम् अनेनैव प्रकारेण इकार उकारयोर्मध्ये यणसन्धिरपि न भवति। इदानीम् अयं विचारः जायते यत् वर्णसमाम्नायः यत्र एते वर्णाः उपदिष्टाः तत्र एकः एव अकारः दृश्यते, ह्रस्वः। तस्य 18 भेदाः भवन्ति। तत्र लघुसिद्धान्तकौमुद्यां लिखितमस्ति ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव। एकस्य ह्रस्वस्य अकारस्य संवृतः प्रयत्नः भवति, किन्तु यदा तस्य विजातीयेन सह यदा सम्बन्धः कर्तव्यः भवति, दीर्घेण सह प्लुतेन सह वा कर्तव्यः भवति, तदा सः विवृतः भवति। तदा उच्यते अत्र अकारस्य संवृत इति न विवृतोपदेशः कर्तव्यः। अकारस्य विवृतोपदेशः कर्तव्यः। अयम् आकारः विवृतः उपदिष्टः स्यात् इति अर्थः। यह आकार विवृत उपदिष्ट होता
तो कितना अच्छा होता। विवृत और विवृत मिला करके अकस्वर्णे दीर्घ से दीर्घ हो जाता, और शौच आलय, देव आलय, भोजन आलय में जो ह्रस्व आकार है वह भी विवृत होता, और आलय का आकार भी विवृत होता, और पुनः संवृत को विवृत करने की जरूरत नहीं पड़ती। इसलिए कहा अकारस्य विवृतोपदेशः कर्तव्यः। कहा किमर्थः, क्या प्रयोजन है, आकार ग्रहणार्थः, आकार का ग्रहण हो। अयम अकारः विवृतः ह्रस्व अकारः विवृतः यदि भवति चेत् दीर्घाकारस्य अपि ग्रहणं कारयिष्यति। तदा उच्यते किम कारणम न गृह्णीयात्। कौन सा कारण है कि यह ग्रहण नहीं कर पाता है। कहते हैं विवार भेदात्। यह विवार भेद होने से, एक संवार है, एक संवृत है और एक विवृत है, तो संवृत विवृत का बोध नहीं करा पाएगा। क्योंकि हमारे यहाँ शास्त्र में नियम है कि जिनका स्थान और आभ्यंतर प्रयत्न एक होता है वहीं अपने सवर्णी के बोधक होते हैं। तो जिसका स्थान और आभ्यंतर प्रयत्न एक होगा, तो यहाँ पर स्थान तो एक हो जाएगा लेकिन आभ्यंतर प्रयत्न भेद होगा, इसलिए यहाँ पर बोध नहीं करा पाएगा। इसलिए का भी बोधक आकार का विवृतोपदेश कहना चाहिए, ऐसा भाष्यकार कहते हैं। किमुच्यते विवार भेदादिति न पुनः काल भेदादपि। कहते हैं कि काल भेद आप क्यों नहीं कहते हो। यथैव ह्ययम विवार भिन्नः एवं काल भिन्नोपि। जिस प्रकार से यह विवार भिन्न है, इसका विवृत प्रयत्न है, उसी प्रकार से यह दीर्घ होने से काल की भी भिन्नता इसमें देखी जाती है। तो आप काल भेद भी कहो। यहाँ प्रश्न उठता है विवार किसे कहते हैं मित्रों। तो कहते हैं विवारयति विकासयति आस्यम इति विवारः। जो मुख को अत्यंत विवृत कर देता है, खोल देता है, उसे हम विवार कहते हैं। और वह क्या है, प्रयत्न है। तो इसलिए संवार और विवार, संवृत और विवृत। तो सत्यमेतत् वक्ष्यति। कहते हैं कैसे जानते हैं। तो मैंने आपको अभी बताया कि तुल्यास्य प्रयत्नम सवर्णम। यहाँ पर आस्य ग्रहण का प्रयोजन है। कहते हैं आस्य क्या होता है, तो आस्य मुखः। आस्य जेसाम तुल्योदेशः प्रयत्नश्च ते सवर्ण संज्ञा भवन्ति इति। आस्य में जिनका तुल्य स्थान है, देश है, जहाँ वह उत्पन्न होते हैं, उनकी सवर्ण संज्ञा होती है। विवार भिन्न की सवर्ण संज्ञा नहीं होती है, इसलिए विवृत प्रयत्न का कोई प्रश्न नहीं है। पुनः आक्षेप भाष्य कहता है किम पुनरिदम विवृतोपदिश्यमानस्य प्रयोजनम अन्वाख्यायते आहोषित संवृतस्य उपदिश्यमानस्य विवृतोपदेशश्च्युत्यते। क्या यह विवृत जो उपदिश्यमान है, कहा गया है, उसका प्रयोजन का आख्यान कहते हैं, अथवा संवृत जो उपदिष्ट है उसका विवृत आप कहना चाहते हैं। तो कहते हैं कि जो विवृत है उसी के प्रयोजन का हम अन्वाख्यान कहते हैं। क्योंकि यह सूत्र है, यह संवृत करता है। कहते हैं कि इत्यकारस्य विवृतस्य संवृतता प्रत्यापत्तिम शास्त्री। संवृत के प्रत्यापत्ति को यह शासित करता है ना। संवृतत्व गुण विशिष्ट करने के लिए असूत्र नहीं बनाते हैं। यह तो बतलाता है कि संवृत भी है। अति खट्वः अतिमालः इत्यादि में विवृतत्व की प्राप्ति होती है, उसी की यह प्रत्यापत्ति बतलाता है। कहते हैं कि वेद में नहीं लोक में आकार यह विवृत है। कहते हैं क्या होगा, यह व्यापक ही होगा मित्रों। और फिर आगे, इससे आगे मैं आपको आगे की वीडियो में उपस्थित करूँगा। तब तक के लिए आप इतना तैयार करें, पुनः इच्छा करें। अस्तु शम तावत्।